अथ श्री सूर्याष्टम सांब उच आदिदेवनमस्तभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर प्रभा सत्ताश्वरथ सत्ताथ प्रचण्डं कश्यपात्मजम् श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम् लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् त्रैगुण्यं च महाशूरं ब्रह्म विष्णु महेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहं ब्रह्मितं तेजपुञ्जम च वायुमाकाशेवच प्रभुं च स णमाम्यां बन्धुकपुष्पसङ्काशं हारकुण्डलभूषितम् एकचक्रधरं देवं तं सूर्यं प्रणमाम्यां तं सूर्यं जगत्कर्तारं महातेज णमाम्यहं तं सूर्यं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहं सूर्याष्टकं पठे नित्यं गृहपीडाप्रणाशनं अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत् आमिषं मधुपानं च यः करोति रवेर्दिने सप्तजन्म भवेद्रोगी जन्म जन्म दरिद्रता स्त्रीतैलमधुमांसानि ये त्यजन्ति रवेर्दिनि व्याधिः शोकदारिद्र्यं सूर्यलोकं स गच्छति इति शिवप्रोक्तं सूर्याष्टकं सम्पूर्णम् ॐ तत्सत् सर्वे जनाः सुखिनो भवन्तु एल्लरिगु रथसप्तमीयशुभाशयलु ಧನ್ಯವಾದಗಳು